दक्षिणामूर्त्याष्टकम् विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिर्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवा पुरो जगदिदं प्राणिविकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगी वयस्तेच्छया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात्त्वमसीति वेदवचसा यो बोधयत्याश्रिताम् यत्साक्षात्करणात् भवेन पुनरावृत्तिं भवान्नोहितौ तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये नानाचित्रगडोदरस्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव बान्धवनुवाते तमस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये देहं प्राणं इन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः श्रीबालान्तजडोपमास्मृति भ्रान्तादृशं वादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणी तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्द्रसदृशो माह्यं समच्छादनात् सर्वमात्रकरणोपसंहरणतो यो बोधशक्तः पुमान् प्रागस्वाससति प्रबोधसमये यः प्रज्ञविज्ञायते तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये बाल्यादिष्टपि जाग्रता शिशुता सर्वास्यस्तास्मपि व्यावृत्ता स्मृतस्तमाननित्यन्तान् सुरतं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बद्धतः शिष्याचार्यतया तथैव पितृपुत्राद्यर्पणाभेदतः स्वप्ने जाग्रति वा एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये दूरम्बास्यतु लोहिलो नरनाथो हिमांशुपुमान् विद्यावाति चराचरात्
तत्त्वमिदं यस्यैव मूर्त्यष्टकम् नानार्चिच्च न विद्यते विपुषतां यस्मात् विभोः तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये सर्वतत्त्वमिति स्फुटे कृतमिदं यस्मादपुष्टिं स्तवे तेन श्रवणादतमनः ज्ञानात् सङ्कीर्तनात् सर्वतत्त्वमहमिति स्यादीश्वरत्वं सदा सिद्धे तत्पुनरस्तदा परिणतं चैश्वर्यमव्याहतम् सिद्धे तत्पुनरस्तदा परिणतं चैश्वर्यमव्याहतम् इति श्रीदक्षिणामूर्त्यष्टकं सम्पूर्णम्।